ध्येयं सदा परिभवघ्नमभीष्टदोहम् तीर्थास्पदं शिवविरिञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दं त्यक्त्वा सुदुस्त्यजसुरेप्सितराज्यलक्ष्मीं धर्मिष्ठ आर्यवचसा यदगादरण्यम् मायामृगं दयितयेप्सितमन्वधावत् वन्दे महापुरुषते चरणारविन्दम् वन्दे नन्दव्रजस्त्रीणां पादरेणुमभीक्ष्णशः यासां हरिकथोद्गीतं पुनाति भुवनत्रयम् यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यम् तं व्याससूनुमुपयामि गुरुं मुनीनां मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले डमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तं अत्रिवरदं भुजषट्कयुक्तम् भगवते दत्तात्रेयाय नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। श्रूयतां देवदेवेश नारायण जगत्पते त्वदीयेनावधानेन कथयिष्ये शुभाः कथाः। अनंतकोटि ब्रह्मांड नायकः सर्वाधारः सर्वेश्वरः सर्वांतर्यामी सर्वकर्ता श्रीकृष्णः तस्य च आन्तरंगिकाः भक्तश्रेष्ठाः गोप्यः गोपाः तदनु भक्तिरसामृतपानोत्सुकाः भवन्तः सर्वे एवं सर्वान् प्रणम्य श्रीमद्भागवत महापुराणस्य भगवतः साक्षात् वाङ्मय शरीरस्य हृदयस्थाने दशमस्कन्धः तत्र च विनाशाय च दुष्कृताम् इति वाक्यं परिरक्षन् सः कृष्णः कंसस्य वधं करोति। यद्यपि सः तस्य मातुलः मथुरानगरस्य राजा बलशाली सैन्यादिमान् किंच दुष्टः नीचः धर्मशत्रुः देवशत्रुः लोकशत्रुः अतः कथंचित् तस्य वधः भवेदेव। यथा राजा तथा प्रजा इति कारणेन बहवः तस्य मैत्रीं भजन्ते, अन्ये सर्वे
बिभ्यन्ति। एवं कंसं हन्तुं कस्यापि मनसि संकल्पः वा प्रयत्नो वा नैव दृश्यते। असाध्यम् अनावश्यकम् किमर्थम् एवं देशे सर्वत्र स्थितिः। अस्यां स्थितौ धर्मस्य ऋषीणां मुनीनां देवानां सज्जनानां साधूनां रक्षणं कंसवधं विना असाध्यम्। धर्म संस्थापनार्थमेव अहं भूमौ अवतीर्णः, अतः अवश्यं मया कंसः मारणीयः इति भगवान् रासोत्सवानन्तरं संकल्पयति। तदानीं तस्य भगवतः बालकृष्णस्य वयः केवलं 10 वर्षीयः, 10 वर्षात्मकं वयः। तस्मिन् एव वयसि सः धर्मस्थापनार्थं कंसनाशार्थं संकल्पयति, तथा सर्वेषां मनसि प्रेरयति। तदर्थं रङ्गस्य आयोजनं चिकीर्षते। स च सर्वोऽपि वृत्तान्तः अद्य अस्माभिः पठनीयानि यानि दशकानि सन्ति, तेषु 4 दशकेषु सः एव सर्वोऽपि वृत्तान्तः अद्य वयं महाभागवतस्य पदवाक्यप्रमाणपारावारपारीणस्य केरळदेशे गुरुवायूरक्षेत्रे सुप्रसिद्धस्य नारायणनम्पुत्तिरि महाकवेः कविताभिः वयं गायामः, पठामश्च। तत्र आदौ कंसः अक्रूरं प्रेषयति। अक्रूरः वृन्दावनम् आगत्य भगवन्तं दृष्ट्वा अत्यन्तं मोहितः सन् शरणं गच्छति। अनन्तरं राजकार्यभारेण प्रेरितः सः रामकृष्णौ वृन्दावनतः मथुरां नेष्यति। इतः आरभ्य वयं एषः सर्वोऽपि वृत्तान्तः दशकैः पठामः। तत्र च अद्य दशकस्य आरम्भः अद्यतनदशकस्य आरम्भः 2070तमदशकतः तदागच्छन्तु। 2070तमं दशकं वयम् इदानीं गायामः, रसास्वादनं कुर्मः। सावधानाः भवन्तु। इदानीं प्रारम्भः। कंसोऽथ नारदगिरा व्रजवासिनं त्वाम्, कंसोऽथ नारदगिरा व्रजवासिनं त्वाम्,
कंसोऽथ नारदगिराव्रजवासिनं त्वाम् आकर्ण्यदीर्णहृदयः स हि गान्धिनेयम् आकर्ण्यदीर्णहृदयः स हि गान्धिनेयम् आकीर्णदीर्णहृदयः स हि गान्धिनेयम् आहूय कार्मुकमखच्छलतो भवन्तम् आहूय कार्मुकमखच्छलतो भवन्तम् आहूय कार्मुकमखच्छलतो भवन्तम् आनेतु मे न महिनो दहिनाथ शायिन् आनेतु मे न महिनो दहिनाथ शायिन् आनेतु मे न महिनो दहिनाथ शायिन् उत्तमम् अक्रूर एष भवदङ्घ्रिपरश्चिराय अक्रूर एष भवदङ्घ्रिपरश्चिराय अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् तस्याज्ञयैव पुनरीक्षितुमुद्यमतस्त्वाम् तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरम् बभार आनन्दभारमतिभूरितरम् बभार आनन्दभारमतिभूरितरम् बभार उत्तमम् सोऽयं रथेन सुकृती भवतो निवासम् सोऽयं रथेन सुकृती भवतो निवासम् सोऽयं रथेन सुकृती भवतो निवासम् गच्छन् मनोरथगणांस्त्वयि धार्यमाणा गच्छन् मनोरथगणांस्त्वयि धार्यमाणान् गच्छन् मनोरथगणांस्त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवम् आस्वादयन् मुहुरपाय भयेन दैवम् आस्वादयन् मुहुरपाय भयेन दैवम् सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् उत्तमम् द्रक्ष्यामि वेदशतगीतगतिं पुमांसम् द्रक्ष्यामि वेदशतगीतगतिं पुमांसम् द्रक्ष्यामि वेदशतगीतगतिं पुमांसम् प्रक्ष्यामि किं स्विदपि नाम परिष्वजेय प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयम् प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयम् किं वक्ष्यते स खलु मां क्वनुवीक्षितः स्यात् किं वक्ष्यते स खलु मां क्वनुवीक्षितः स्यात् किं वक्ष्यते स खलु मां क्वनुवीक्षितः स्यात् तं निनाय स भवन्मयमेव मार्गम् इत्थं निनाय सबवन्मयमेव मार्गम् इत्थं निनाय सबवन्मयमेव मार्गम् उत्तमम् भूयः क्रमादभिविशन् भवदङ्घ्रिपूतम् भूयः क्रमादभिविशन् भवदङ्घ्रिपूतम् भूयः क्रमादभिविशन् भवदङ्घ्रिपूतम् वृन्दावनं हरविरिञ्च सुराभिवन्द्यम् बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे आनन्दमग्न इव लग्न इव प्रमोहे
आनन्दमग्न इव लग्न इव प्रमोहे किं दशान्तरमवापन पङ्कजाक्ष किं दशान्तरमवापन पङ्कजाक्ष किं दशान्तरमवापन पङ्कजाक्ष उत्तमम् पश्यन्नवन्दत भवद्विहृतिस्थलानि पश्यन्न वन्दत भवद्विहृतिस्थलानि पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्ववेष्टत भवच्चरणाङ्कितेषु पांसुष्ववेष्टत चरणाङ्कितेषु पांसुष्ववेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाता किं ब्रूमहे बहुजना हि तदापि जाताः किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन् एवं तु भक्तितरला विरलाः परात्मन् एवं तु भक्तितरला विरलाः परात्मन् उत्तमम् सायं सगोपभवनानि भवच्चरित्र सायं सगोपभवनानि भवच्चरित्र सायं सगोपभवनानि भवच्चरित्र गीतामृतप्रसृतकर्णरसायनानि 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 पश्यन् प्रमोदसरितेव किलोह्यमानः पश्यन् प्रमोदसरितेव किलोह्यमानः पश्यन् प्रमोदसरितेव किलोह्यमानः गच्छन् भवद्भवन सन्निधि मन्वयासीत् गच्छन् भवद्भवनसन्निधिमन्वयासीत् गच्छन् भवद्भवनसन्निधिमन्वयासीत् उत्तमम् तावद्ददर्श पशुदोह विलोकलोलम् तावद्ददर्श पशुदोह विलोकलोलम् तावद्ददर्श पशुदोह विलोकलोलम् भक्तोत्तमागतिमिव प्रतिपालयन्तम् भक्तोत्तमा गतिमिव प्रतिपालयन्तम् भक्तोत्तमा गतिमिव प्रतिपालयन्तम् भूमन् भवन्तमयमग्रजवन्तमन्तः भूमन् भवन्तमयमग्रजवन्तमन्तः भूमन् भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तम् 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 उत्तमम् सायन्तनाप्लवविशेषविविक्तगात्रौ सायन्तनाप्लवविशेषविवक्तगात्रौ सायन्तनाप्लवविशेषविविक्तगात्रौ विशेष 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 विशेषविविक्तगात्रौ पीतनीलरुचिराम्बरलोभनीयौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेषौ नातिप्रपञ्चधृतभूषणचारुवेषौ
नातिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श मन्दस्मितार्द्रवदनौ स युवां ददर्श मन्दस्मितार्द्रवदनौ स युवां ददर्श उत्तमम् दूराद्रथात् समवरुह्य नमन्तमेनम् दूराद्रथात् समवर्ह्य नमन्तमेनं दूराद्रथात् समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् उत्थाप्य भक्तकुलमौलिमथोपगूहन् उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी हर्षान्विताक्षरगिरा कुशलानुयोगी हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोऽथ गृहं निनेथ पाणिं प्रगृह्य सबलोऽथ गृहं निनेथ पाणिं प्रगृह्य सबलोऽथ गृहं निनेथ उत्तमम् नन्देन साकममितादरमर्चयित्वा नन्देन साकममितादरमर्चयित्वा नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्यवार्ताम् तं यादवं तदुदितां निशमय्य वार्ताम् तं यादवं तदुदितां निशमय्य वार्ताम् गोपेषु भूपतिनिदेशकथां निवेद्य गोपेषु भूपतिनिदेशकथां निवेद्य गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिह तेन निशामनैषीः नानाकथाभिरिहतेन निशामनैषीः नानाकथाभिरिहतेन निशामनैषीः उत्तमम् चन्द्रागृहे किमुत चन्द्रभगागृहेऽनु चन्द्रागृहे किमुत चन्द्रभगागृहेऽनु चन्द्रागृहे किमुत चन्द्रभगागृहेऽनु राधागृहेऽनु भवने किमु मैत्रविन्दे राधागृहेऽनु भवने किमु मैत्रविन्दे राधागृहेऽनु भवने किमु मैत्रविन्दे धूर्तो विलम्बत इति प्रमदाभिरुच्चैः धूर्तो विलम्बत इति प्रमदाभिरुच्चैः धूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः आशङ्कितो निशिमरुत्पुरनाथपायाः आशङ्कितो निशिमरुत्पुरनाथपायाः उत्तमम् इति अक्रूरस्य गोकुलयात्रा वृन्दावनप्राप्ति भगवत्समागम भगवत्कृतसत्कारादीनां वर्णनं 270तमं दशकं सद्विकम् भक्तवत्सल भगवान की जय। निशमय्य तवाथ यानवार्तां भृशमार्ताः पशुपालबालिकास्ताः निशमय्य तवाथ यानवार्तां भृशमार्ताः पशुबालबालिकास्ताः निशमय्य तवाथ यानवार्तां भृशमार्ताः पशुपालबालिकास्ताः किमिदं कथन्वितीमाः
समवेताः परिदेवितान्यकुर्वन् किमिदं कथं द्वितीमाः समवेताः परिदेवितान्यकुर्वन् किमिदं कथं द्वितीमाः समवेताः परिदेवितान्यकुर्वन् उत्तमम्। करुणानिधिरेष नन्दसूनुः कथमस्मान् विसृजेदनन्यनाथाः करुणानिधिरेष नन्दसूनुः कथमस्मान् विसृजेदनन्यनाथाः करुणानिधिरेष नन्दसूनुः कथमस्मान् विसृजेदनन्यनाथाः बत नः किमुदैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः बत नः किमुदैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः बत नः किमुदैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च చంద్రిక గారు ఉన్నారండి? అవునవును. చరమప్రహరే ప్రతిష్టమాన సహ పిత్రా నిజమిత్రమండలైశ్చ చరమప్రహరే ప్రతిష్టమాన సహ పిత్రా నిజమిత్రమండలైశ్చ परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम् परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम् परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम् उत्तमम्। अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये द्रुतमित्याश्वसिता वधूरकार्षीः अमृताम्बुनिधौ निमज्जयिष्ये धृतमित्याश्वसिता वधूरकार्षीः अमृताम्बुनिधौ निमज्जयिष्ये धृतमित्याश्वसिता वधूरकार्षीः उत्तमम्। स विषादभरं सयाञ्चमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः सविषादभरं सयाञ्चमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः सविषादभरं सयाञ्चमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः विदुतद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथे निर्गतो भूः मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः उत्तमम्। अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानाम् అనసా బహులేన వల్లవానాం మనసా చానుగతోథ వల్లభానాం అనసా బహులేన వల్లవానాం మనసా చానుగతోథ వల్లభానాం वनमार्तमृगं विषण्णवृक्षं समतीतो यमुना तटीमयासीः వనమార్తమృగం విషణ్ణ వృక్షం సమతీతో యమునా తటీమయాసీః వనమార్తమృగం విషణ్ణ వృక్షం
वनमार्तभृगं विषण्णवृक्षं समतीतो यमुनातटीमयासीः उत्तमम्। नियमाय निमज्जवारिणि त्वाम् अभिवीक्ष्याथ रथेऽपि गान्धिनेयः नियमाय निमग्नवारिणि त्वाम् अभिवीक्ष्याथ रतेऽपि गान्धिनेयः नियमाय निमग्नवारिणि त्वाम् अभिवीक्ष्याथ रतेऽपि गान्धिनेयः विवशो जनिकिन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् विवशो जनिकिन्विदन्तं विवशो जनिकिन्विदं विभोस्ते ननु चित्रं तव लोकनं समन्तात् विवशो जनिकिन्विदन्तं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् विवशो जनिकिन्विदं विभोस्ते विवशो जनिकिन्विदं विभोस्ते उत्तमम्। पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धोघपरीतमालुलोके अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीतमालुलोके अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीतमालुलोके उत्तमम्। सतदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः सतदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः सतदा परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलका वृतो ययौ त्वाम् अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौ त्वाम् अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौ त्वाम् उत्तमम्। किमु शीतलिमा महाञ्जले यत् पुलकोसाविति चोदितेन तेन किमु शीतलिमा महाञ्जले यत् पुलकोसाविति चोदितेन तेन किमु शीतलिमा महाञ्जले यत् पुलकोसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वम् अतिहर्ष निरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वम् अतिहर्ष निरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वम् उत्तमम्। इति भगवतः मथुरा प्रस्थानवर्णनं यमुना जले अक्रूरस्य भगवत्स्वरूप साक्षात्कारादिवर्णनं च 370तमं दशकम्। वृंदावन संचारी कृष्ण की जय। इदानीं शार्दूल विक्रीडितम्। सम्प्राप्तो मथुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन्
सम्प्राप्तो मधुरां निनार्दविगमे तन्त्रान्तरस्मिन् वसन् सम्प्राप्तो मधुरां दिनार्धविगमे तन्त्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैर्यातः पुरीमीक्षितुम् आरामे विहिताशनः सखिजनैर्यातः पुरीमीक्षितुम् आरामे विहिताशनः सखिजनैर्यातः पुरीमीक्षितुम् प्रापो राजपथं चिरश्रुतिधृतव्यालोककौतूहल प्रापो राजपथं चिरश्रुतिधृतव्यालोककौतूहल प्रापो राजपथं चिरश्रुतिधृतव्यालोककौतूहल स्त्रीपुंसोद्यदगण्यपुण्य स्त्रीपुं किमस्ति तत्र पुण्य निगलैः निगलैः स्त्रीपुंसोद्यद निराकृष्यमाणो नु किम् स्त्रीपुंसोद्यदगण्यपुण्यनिगलैः आकृष्यमाणो नु किम् स्त्रीपुंसोद्यदगण्यपुण्यनिगलैः आकृष्यमाणो नु किम् अच्छा निगलैः निगलैः स्त्रीपुंसोद्यदगण्यपुण्यनिगलैः आकृष्यमाणो नु किम् स्त्रीपुंसोद्यदगण्यपुण्यनिगलैः आकृष्यमाणो नु किम् निगलाः नाम शृङ्खलाः इति नूतनोऽयं शब्दः अस्तु उत्तमम् तत्र अक्षराणि गतानि त्वत्पाद चतुर्थमक्षरम् त्वत्पादद्युतिवत्सरागसुभगाः दद्युतिवत्सरागसुभगास्त्वन्मूर्तिवद्योषितः त्वत्पादत्युतिवत्सरागसुभगा त्वन्मूर्तिवद्योषितः त्वत्पादत्युतिवत्सरागसुभगा त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोलाभवदृष्टिवत् सम्प्राप्ता विलसत्पयोधररुचो लोलाभवदृष्टिवत् सम्प्राप्ता विलसत्पयोधररुचो लोलाभवदृष्टिवत् हारिण्यस्त्वदुरस्थलीव दयिते मन्दस्मितप्रौढिवत् हारिण्यस्त्वदुरस्थलीव दयिते मन्दस्मितप्रौढिवत् हारिण्यस्त्वदुरस्थलीव दयिते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिताः कचौघरुचिवद्राजत्कलापाश्रिताः नैर्मल्योल्लसिताः कचौघरुचिरुचिवद्राजत्कालपाश्रिताः नैर्मल्योल्लसिताः कचौघरुचिवद्राजत्कलापाश्रिताः उत्तमम् उत्तमम् तासामाकलयन्नपाङ्गवलनैर्मोदं प्रहर्षाद्भुत तासामाकलयन्नपाङ्गवलनैर्मोदं प्रहर्षाद्भुता तासामाकलयन्नपाङ्गवलनैर्मोदं प्रहर्षाद्भुता व्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् व्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् व्यालोलेषु जनेषु तत्र रजकं कञ्चित्पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृथा सोऽप्याप पुण्यां गतिम्
सद्यस्तस्य करेण शीर्षमहो महृथा सोऽप्यापपुण्यां गतिम् सद्यस्तस्य करेण शीर्ष महृथा सोऽप्यापपुण्यां गतिम् उत्तमम्। भूयो वायकमेकमायतमतिं तोषेण वेषोचितम् भूयो वायकमेकमायतमित्तमतिं तोषेण वेषोचितम् भूयो वायकमेकमायतमतिं तोषेण वेषोचितम् दाश्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मनाम् दाश्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मनाम् दाश्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मनाम् मालाभिस्तबकैस्तवैरपि पुनर्माला कृता मानितः मालाभिस्तबकैस्तवैरपि पुनर्माला कृता मानितः मालाभिस्तबकैस्तवैरपि पुनर्माला कृता मानितः भक्तिं तेन वृतां दिदेशिथ परां लक्ष्मीं च लक्ष्मीपते भक्तिं तेन वृतां दिदेशिथ परां लक्ष्मीं च लक्ष्मीपते भक्तिं तेन वृतां दिदेशिथ परां लक्ष्मीं च लक्ष्मीपते उत्तमम्। कुब्जामब्जविलोचनां पथि पुनर्दृष्टाङ्गरागे तया कुब्जामब्जविलोचनां पति पुनर्दृष्ट्वाङ्गरागे तया कुब्जामब्जविलोचनां पति पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददास्तस्यां महान्तं हृदि दत्ते साधु किलाङ्गरागमददाह तस्या महान्तं हृदि दत्ते साधु किलाङ्गरागमददाह तस्या महान्तं हृदि तदास्तस्य ओके दत्ते साधु किलाङ्गरागमददास्तस्य महान्तं हृदि दत्ते साधु किलाङ्गरागमददास्तस्य महान्तं हृदि चित्तस्थामृजुतामथ प्रथयितुं गात्रेऽपि तस्या स्फुटम् चित्तस्थामृजुतामथ प्रथयितुं गात्रेऽपि तस्या स्फुटम् चित्तस्थामृजुतामथ प्रथयितुं गात्रेऽपि तस्या स्फुटम् गृह्णन् मञ्जुकरेण तामुदनयस्तावज्जगत्सुन्दरीम् गृह्णन् मञ्जुकरेण मुदनयः तावज्जगत्सुन्दरीम् गृह्णन् तावज्जगत्सुन्दरीम् मళ్ళీ गृह्णन् मञ्जुकरेण तामुदनयः तावज्जगत्सुन्दरीम् ఓ మళ్ళీ అదే తప్పు ఓకే గృహ్ణన్ మంజుకరేణ తాముదనయస్తావజ్జగత్సుందరీం గృహ్ణన్ మంజుకరేణ తాముదనయస్తావజ్జగత్సుందరీం उत्तम उत्तम तावन्निश्चित वैभवास्तव विभो नात्यन्त पापा जनाः तावन्निश्चित वैभवास्तव विभो नाद्यन्त पापा जनाः तावन्निश्चित वैभवास्तव विभो नाद्यन्त पापा जनाः यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकम् यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं यत्किञ्चित् ददते स्म शक्त्यनुगुणं
नुगुणं ताम्बूलमाल्यादिकम् शक्त्यनुगुणं पुनः एकवारं शक्त्यनुगुणं यत्किञ्चित् ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकम् गृह्णानः कुसुमादिकिञ्चन तदा मार्गेण मार्गे मार्गे गुरुजी मार्गे निबद्धाञ्जलिः अंजलिः गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः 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 नातिष्ठं बतः यतोऽद्य विपुलामार्तिं व्रजामि प्रभो नातिष्ठं बतः यतोऽद्य विपुलाम् आर्तिं व्रजामि प्रभोः प्रभो that's नातिष्ठं बतः यतोऽद्य विपुलाम् आर्तिं व्रजामि प्रभो उत्तम उत्तम नारायण एष्यामीति विमुक्तयापि भगवन्नाले पदात्र्या तया एष्यामीति विमुक्तयापि भगवन् नालेपदात्र्यातया एष्यामीति विमुक्तयापि भगवन् नालेपदात्र्यातया दूरात् कातरया निरीक्षितगतिस्त्वं प्राविशो गोपुरम् दूरात् कातरया निरीक्षितगतिस्त्वं प्राविशो गोपुरम् दूरात् कातरया निरीक्षितगतिस्त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागममहाहर्षोल्ललद्देवकी आघोषानुमितत्वदागममहाहर्षोल्ललदेवकी సార్ మళ్ళా చెప్పరా గురించి आघोषानुमितत्वदागममहाहर्षोल्ललद्देवकी आघोषानुमितत्वदागममहाहर्षोल्लदेवकी वक्षोजप्रगलत्पयोरसमिषात्वत्कीर्तिरन्तर्गता वक्षोजप्रगलत्पयोरसमिषात्वत्कीर्तिरन्तर्गता वक्षोज प्रगल्पयोरसमिषात्वत्कीर्तिरन्तर्गता त्वत्कीर्तिरन्तर्गता उत्तमम् त्वत्कीर्तिरन्तर्गता अष्टमः आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण नु तेजसानुपुरुषैर्दूरेण दत्तान्तरः माधुर्येण नु तेजसानुपुरुषैर्दूरेण दत्तान्तरः माधुर्येण नु तेजसानुपुरुषैर्दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः प्रागृह्णाः समरोपयः किल समाक्राङ्क्षीरभाङ्क्षीरपि प्रागृह्णाः समरोपयः किल समाक्राक्षीरम्
रभां क्षीरपि प्रागृह्णाः समरोपयः किल समाक्राक्षीरभां क्षीरपि उत्तमम् उत्तमम्। श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः। श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः। श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भतूर्योपमः। चापध्वंस महाध्वनिस्तव विभो देवानरोमाञ्चयत्। चापध्वंसमहाध्वनिस्तव विभो देवा नरोमाञ्चयत्। चापध्वंसमहाध्वनिस्तव विभो देवा नरोमाञ्चयत्। कंसस्यापि च वेपथुस्तदुदितः कोदण्डखण्डद्वयी। कंसस्यापि च वेपदुस्तदितुदितः तदुदितः वेपदुस्तदुदितः कोदण्डखण्डद्वयी। कंसस्यापि च वेपदुस्तदुदितः कोदण्डखण्डद्वयी। कंसस्यापि च वेपथुस्तदुदितः कोदण्डखण्डद्वयी। कंसस्यापि च वेपदुस्तदुदितः कोदण्डखण्डद्वयी। कंसस्यापि च वेपदुस्तदुदितः कोदण्डखण्डद्वयी। ताभ्याहतरक्षिपूरुषरवैरुत्कूलितो भूत्वया। चण्डाभ्याहतरक्षिपूरपुरुषवैः उत्कूलितो भूत्वया। चण्डाभ्याहतरक्षिपूरुषरवैः उत्कूलितो भूत्वया। चण्डाभ्याहत रक्षिपूरुषरवैः उत्कूलितः अभूत्वया। उत्तम। अग्रे शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः। शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः। शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः। सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकाम्। सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकाम्। सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकाम्। श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन्। श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन्। श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन्। आनन्दन् अवतारकार्यघटनाद् वातेश संरक्षमाम्। आनन्दन्नवतारकार्यघटनाद् वातेश संरक्ष माम्। नवतारकार्यघटनाद् वातेश संरक्ष माम्। उत्तमम्। इति भगवतः मथुरापुरी प्रवेश रजकनिग्रह वायसमालाकार कुब्जानुग्रह धनुर्भंगादिवर्णनम वायक मालाकार कुब्जानुग्रह धनुर्भंगादिवर्णनम चतुस्सप्ततितमं दशकम्। मथुराधीश कृष्ण की जय। प्रातः संत्रस्त भोज क्षितिपति वचसा प्रस्तुते मल्लतूर्ये। प्रातः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये। प्रातः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतूर्ये।
सिंहे राज्ञां च मञ्चान्नभिययुषि गते नन्दगोपेऽपि हर्म्यम् सङ्घे राज्ञां च मञ्चानभिययुषि गते नन्दगोपेऽपि हर्म्यम् सङ्घे राज्ञां च मुञ्चानभिययुषि गते नन्दगोपेऽपि हर्म्यम् कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेषः कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेषः कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेषः रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीढम् रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीढम् रङ्गद्वारं गतो भूः कुपितकुवलया पीडनागावलीढम् श्रद्धराय उत्तमम् पापिष्ठापेहि मार्गात् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः पापिष्टापेहि मार्गात् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः निष्ठुरक्रुद्धबुद्धेः पापिष्टापेहि मार्गात् द्रुतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्ठस्य प्रणोदात् अधिकजवजुषा हस्तिना गृह्यमाणः अम्बष्टस्य प्रणोदात् अधिकजवजुषा हस्तिना गृह्यमाणः अम्बष्टस्य प्रणोदा अधिकजवजुषा हस्तिना गृह्यमाणः केलीमुक्तोऽथ गोपी कुचकलशचिरस्पर्धिनं कुम्भमस्य केळीमुक्तोऽथ गोपी कुच कलशचिरस्पर्धिनं कुम्भमस्य केळीमुक्तोऽथ गोपी कुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासि व्याहत्यालीयथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासि व्याहत्यालीयथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासि हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रम् Akamira. Siddharanga. ओके हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रम् हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रम् क्रीडन्नापत्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवम् क्रीडन्नापत्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवम् क्रीडन्नापत्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवम् मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे मूलादुन्मूल्य तन्मूलगमहितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिर्ललितविरचितं राधिकायै दिशेति प्रादास्त्वं हारमेभिर्ललितविरचितं राधिकायै दिशेति प्रादास्त्वं हारमेभिर्ललितविरचितं राधिकायै दिशेति उत्तमम् उत्तमम्
गृह्णानं दन्तमंसे युतमथ हलिना रङ्गमङ्गाविशन्तम् गृह्णानं दन्तमंसे युतमथ हलिना रङ्गमङ्गाविशन्तम् गृह्णानं दन्तमंसे युतमथ हलिना रङ्गमङ्गाविशन्तम् त्वां मङ्गल्याङ्गभङ्गीरभसरितमनो लोचना वीक्ष्य लोकाः त्वां मङ्गल्याङ्गभङ्गीरभसहृतमनोलोचना वीक्ष्य लोकाः त्वां मङ्गल्याङ्गभङ्गीरभसहृतमनोलोचना वीक्ष्य लोकाः हंहो धन्यो नुनन्दो नहि नहि पशुपालाङ्गना नो यशोदा हंहो धन्यो नुनन्दो नहि नहि पशुपालाङ्गनानो यशोदा हंहो धन्यो नुनन्दो नहि नहि पशुपालाङ्गनानो यशोदा नो नो धन्ये क्षणास्मस्त्रिजगति वयमेवेति सर्वे शशंसुः नो नो धन्ये क्षणास्मस्त्रिजगति पयमेवेति सर्वे वयमेवेति सर्वे शशंसुः नो नो धन्ये क्षणास्मस्त्रिजगति वयमेवेति सर्वे शशंसुः पूर्णं ब्रह्मैव साक्षान् निरवधि परमानन्दसान्द्रप्रकाशम् पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्रप्रकाशम् पूर्णं ब्रह्मैव साक्षात् निरवधि परमानन्दसान्द्रप्रकाशम् गोपेषु त्वं व्यलासीर्न खलु बहुजनैस्तावदावेदितो भूः गोपेषु त्वां व्यलासीः न खलु बहुजनैस्तावदा वेदितो भूः गोपेषु त्वं व्यलासीः न खलु बहुजनैस्तावदा वेदितो भूः दृष्ट्वा तत्त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः दृष्ट्वा तत्त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः दृष्ट्वा तत्त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दा विपापाः सरसमभिजगुस्त्वत्कृतानि स्मृतानि पूर्णानन्दा विपापाः सरसमभिजगुः त्वत्कृतानि स्मृतानि पूर्णानन्दा विपापाः सरसमभिजगुस्त्वत्कृतानि स्मृतानि उत्तम उत्तम चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदे झट झटिति मिथो मुष्टिपातातिरूक्षम् त्वां रामं चाभिपेदे झट झटिति मिथो मुष्टिपातातिरूक्षम् त्वां रामं चाभिपेदे झट झटिति मिथो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षण विविधरणान्यासतां तत्र चित्रम् उत्पातापातनाकर्षण विविधरणान्यासतां तत्र चित्रम् उत्पातापातनाकर्षण विविधरणान्यासतां तत्र चित्रम्
मृत्योः प्रागेव मल्लप्रभुरगदमयं भूरिशो बन्धमोक्षान् मृत्योः प्रागेव मल्लप्रभुरगमदयं भूरिशो बन्धमोक्षान् मृत्योः प्रागेव मल्लप्रभुरगमदयं भूरिशो बन्धमोक्षान् उत्तमम् आधिक् कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ हाधिः कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ हाधिः कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीम् न द्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाणे तदानीं न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीम् चाणूरन्तं करोद्भ्रामणविगलदशुं पोथयामासि थोर्व्याम् चाणूरं ब्राह्मणविगलदसुं प्रोथयामासि थोर्व्याम् चाणूरं तं भ्रामणविगलदसुं पोथयामासि थोर्व्याम् पिष्टो भून्मुष्टिकोऽपि द्रुतमथ हलिना नष्टशिष्टैर्दधावे पिष्टो भून्मुष्टिकोऽपि द्रुतमथ हलिना नष्टशिष्टैर्दधावे पिष्टो भून्मुष्टिकोऽपि द्रुतमथ हलिना नष्टशिष्टैर्दधावे वीररसकाव्यमिदम् उत्तमम् कंसः संवार्य तूर्यं खलमतिरविदन् कार्यमार्यान् पितॄंस्तान् कंसः संवार्य तूर्यं खलमतिरविदन् कार्यमार्यान् पितॄंस्तान् कंसः संवार्य तूर्यं खलमतिरविदन् कार्यमार्यान् पितॄंस्तान् आहन्तुं व्याप्तमूर्तेस्तव च समशिषद् दूरमुच्चारणाय आहन्तुं व्याप्तमूर्तेस्तव च समशिषद्दूरमुत्सारणाय आहन्तुं व्याप्तमूर्तेस्तव च समशिषद्दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्जमञ्जन्नुदञ्चत् रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चमञ्चन्नुदञ्चत् रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चमञ्चन्नुदञ्चत् खड्गव्यावल्गदुःसङ्ग्रहमपि च हठात् प्रागृहीरौग्रसेनिम् खड्गव्यावल्ग दुःसङ्ग्रहमपि खड्गव्यावल्ग दुःसङ्ग्रहमपि खड्गव्यावल्ग दुःसङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् खड्गव्यावल्ग दुःसङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् उत्तमम् उत्तमम् नारायण सद्यो निष्पिष्टसन्धिं भुवि नरपतिमाप्य तस्योपरिष्टात् सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तष्टोपरिष्टात् सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तष्टोपरिष्टात् त्वय्यापात्ये तदैव त्वदुपरि पतिता नाकिनां पुष्पवृष्टिः
त्वय्यापात्ये तदैव त्वदुपरि पतितानाकिनां पुष्पवृष्टिः त्वय्यापात्ये तदैव त्वदुपरि पतितानाकिनां पुष्पवृष्टिः किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा स भेजे किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा स भेजे किं किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा स भेजे सायुज्यं त्वद्वधोत्था परमपरमियं वासना कालनेमे सायुज्यं त्वदोत्था परमियं वासना कालनेमेः सायुज्यं त्वद्वदोत्था परमियं वासना कालनेमेः उत्तमम् तद्भ्रातॄनष्टपिष्ट्वा धृतमथ पितरौ सन्नमन्नुग्रसेनम् त्वद्भ्रातॄनष्टपिष्ट्वा धृतमथ पितरौ सन्नमन्नुग्रसेनम् त्वद्भ्रातॄनष्टपिष्ट्वा धृतमथ पितरौ सन्नमन्नुग्रसेनम् कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमं चोद्धवमरगुरोराप्तनीतिं सखायम् भक्तानामुत्तमं चोद्धवममर गुरोराप्तनीतिं सखायं भक्तानामुत्तमं चोद्धवममर गुरोराप्तनीतिं सखायम् लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान् लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान् लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्धि मे सर्वरोगान् उत्तमम् उत्तमम् इति कुवलया पीडवधवर्णनं भगवतः मल्लरङ्गप्रवेशवर्णनं मल्लयुद्धवर्णनं मल्लवधवर्णनं कंसवधादिवर्णनं च पञ्चसप्ततितमं दशकं समाप्तम् दुष्टसंहारक शिष्टरक्षक भगवान् की जय। ओम तत्सत् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वेभ्यः नमस्काराः, धन्यवादाः।